नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रघुवंश महाकाव्यस्य पंचम सर्गस्य प्रश्नोत्तरस्य विषये आलोचयामः। अद्य रघुवंश महाकाव्यस्य पंचम सर्गस्य प्रश्नोत्तरस्य चतुर्थ भागस्य विषये वयम् आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। कालेषु उपपन्नं किं भवति निवारधान्यम् अथवा धान्यम् वरतन्तुः कं गुरुदक्षिणार्थं विनियोजयत कौत्सं कौत्से कः प्रसन्नाः आसीत् वरतन्तुः प्रसन्नवरतन्तुः कं कुत्र नियोजयत कौत्सं गुरुदक्षिणाकार्ये नियोजयत। कालो ह्ययं संक्रमितुं द्वितीयम् इत्यत्र द्वितीयपदेन कस्य ग्रहणम् द्वितीयगृहस्थाश्रमस्य ग्रहणम् द्वितीयाश्रमः कः गृहस्थाश्रमः सर्वोपकारक्षमः आश्रमः कः गृहस्थाश्रमः सर्वाश्रमेषु कल्याणकराश्रमः कः गृहस्थाश्रमः गृहस्थाश्रमः केषां क्षमकरः भवति सर्वेषाम् आश्रमाणां ब्रह्मचर्य वानप्रस्थ सन्न्यासानां गृहस्थाश्रमे प्रवेष्टुं कः कौत्सम् आज्ञापयत वरतन्तुः। अयमेव कालः भवतः गृहस्थाश्रमे प्रवेष्टुं योग्यः इति कः अवदत्। रघुराजः नियोग शब्दस्यार्थः कः आज्ञा अथवा आदेशः। कस्यादेशं श्रोतुं रघुः उत्कंठितो आसीत् कौत्सस्य कः गुरोराज्ञया रघुं प्रत्यागच्छत् कौत्सः किं कर्तुम् आगमद्दिति रघुः अब्रवीत्। कृतार्थयितुं कौत्सः कथं रघुं दरिद्रेति अजानत्। मृण्मय पात्रात् कः व्ययम् अनुमितवान् कौत्सः। रघोरुदारामपि गां निशम्य अत्र गां इत्यस्यार्थः कः वाणीं। रघुः कौत्सं कीदृशीं वाणीं अवदत्। उदारां। कौत्सः किमर्थं नैरास्यम् अन्वभवत्। मृण्मय पात्रं विश्वजित यज्ञ सर्वस्वदान कारणात् निस्वताम तथा
उदारवाणीं श्रुत्वा दक्षिणां नैव प्राप्स्यामि रघोः सकाशात् इति हेतोः नैरास्यम् अन्वभूत्। स्वार्थोपपत्तिः इत्यस्यार्थः कः? स्वकार्य सिद्धिः। सर्वत्र नो वार्तमवेहि राजन् अत्र वाक्ये कर्ता कः? त्वं राजन्। कः तपति सूर्यः? कल्पेत लोकस्य कथं तमिस्रा अत्र वाक्ये अलंकारः कः? उत्प्रेक्ष्यालंकारः। सूर्ये तपत्यावरणाय दृष्टेः कल्पेत लोकस्य कथं तमिस्रा इत्यत्र सूर्येण साकं कविः कं तूलयति? राजा रघूम्। तमिस्रा शब्दस्यार्थः कः? अंधकारः। वार्ताः इत्यस्यार्थः कः? आरोग्यम् अथवा क्षमाक्षमम्। रघोः कुलोचिता का भवति? भक्तिः। प्रतीक्षेषु इत्यस्यार्थः कः? पूज्येषु। पूर्वान् महाभाग तयातिशेषे अत्र तया शब्दस्यार्थः कः? भक्त्या। व्यतीतकालस्त्वः मभ्युपेत अत्र अहं पदेन कस्य ग्रहणं कौत्सस्य? व्यतीतकालस्त्वहं मभ्युपेत अत्र व्यतीतकाल कथने कस्य कालस्य ग्रहणं? विश्वजित यागात् परम इत्यस्य कालस्य ग्रहणं भवति। रघोः कुल परंपरा का पूज्येषु भक्तिः। विषादः इत्यस्यार्थः कः? दुःखम्। अर्थीः कः? कौत्साह। शरीरमात्रेण नरेन्द्रः कः बभूव? राजा रघुः। नरेन्द्रः अत्र विग्रहवाक्यं कथं भवति? नराणां नरेषु वा इन्द्रः। स्तम्भेन इत्यस्यार्थः कः? काण्डेन। स्तम्भेन निवार इवावशिष्टाः अत्र अलंकारः कः? उपमालंकारः। नराधिपः इत्यस्यार्थः कः? राजा। मखः इत्यस्यार्थः कः? यज्ञः अथवा अध्वराः। अकिंचन इत्यस्यार्थः कः? दरिद्राः। व्यनक्ति कस्मिन् लकारे अस्ति? लट लकारे। व्यनक्ति व्यङ्क्तः व्यञ्जन्ति। व्यनक्खि व्यङ्क्थ व्यङ्क्थ। व्यनज्मि व्यञ्ज्वः व्यञ्जमा। स्थाने भवानेक नराधिपः इत्यत्र भवान् पदेन कस्य ग्रहणं भवति? रघोः इत्यस्य ग्रहणं। पर्यायपीताः कः? राहुः। अन्यपक्षे
देवाः हिमांशुः कः चंद्राः हिमांशुश्चंद्रमाश्चंद्राः इति अमरकोशवाक्यम् एकनराधिपाः इत्यस्यार्थः कः अद्वितीय चक्रवर्ती कः स्वस्य निर्धनत्वं प्रकाशयत् रघुराजाः चंद्राः किमर्थं प्रशंसायोग्यः भवति कलाख्य वृद्धि कारणात् कौत्सस्यागमनस्य प्रयोजनं किं गुरुदक्षिणा प्राप्तिः चातकाः कं जलं नैव याचते शरद्घनम् अथवा शरत्कालीन में